वायनसप्ताहस्य आचरणं कुर्मः। अद्य एकः पाठिकाः, श्वः एकः नेता इति उक्तिः। अतः वाचनार्थं भाषापातकं न भवेत्। अहमद्य संस्कृते प्रसिद्धस्य महाकाव्यानां परिचयनं कर्तुम् इच्छामि। संस्कृते महाकाव्यलक्षणयुक्तानि 5 महाकाव्यानि सन्ति। तेषु कविकुलगुरु कालिदासविरचितं रघुवंशं कुमारसम्भवं च अतिप्रसिद्धाः भवति। कालिदासस्य उपमा अतीव मधुरतरमेव। कुमारसम्भवे हिमालयतारम्या तारकासुरवध पर्यन्तं कथा उपवर्णिता अस्ति। रघुवंशनृपाणां वंशकथा एवं सरसालरीत्या रघुवंशमहाकाव्ये वर्णितं। महाकवि माघविरचितं शिशुपालवधं महाकाव्ये श्रीकृष्णेन कृतं शिशुपालस्य वधम् एव विषेदामि। नवस्कदे मङ्गे नवशब्दो न विद्यते इति प्रसिद्धोक्तिः मङ्कस्य काव्यपाण्डवं प्रकटीकरोति। श्रीहर्षकविना विरचितस्य नैषादचरितम् अयि 5 महाकाव्येषु अन्यतमं भवति। नौषधं विद्यौषधम् इत्यदि कथयति। नलतमेन्दो कथा अत्र उपवर्णिता। महाकाव्य लक्षणयुक्ता अन्यं काव्यं भवति भारविविरचितं किरातार्जुनीयम्। महाकवि भारवेः अर्थगौरवं विषयप्रसिद्धमेव। गिराद्वेषधारी परमशिवस्य अर्जुनस्य च कथा महाभारतात् स्वीकृत्येव अत्र परिमृश्यते। एतेषां काव्यानां सम्पत्तिः अस्माकं भाषया अस्ति। तदधिकृत्य सामान्यं परिचयमेव इदं मया कृतं। धन्यवादः। शुभदिवस आशंसाः।